वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे इदमस्ति अष्टाविंशतितमं सत्रम्। शुद्धिकौमुदी पुस्तकं, तस्मिन् पुस्तके त्र्युत्तरशततमं पृष्ठम्, 103 त्र्यधिकशततमं पृष्ठम्। तत्रत्यं वाक्यं पठामि। प्रथमं वाक्यमस्ति, यदि जनाः श्रद्धया कार्यं कुर्वन्ति चेत् देशस्य प्रगतिः सिद्ध्येत्। यदि जनाः श्रद्धया कार्यं कुर्वन्ति चेत् देशस्य प्रगतिः सिद्ध्येत्। दीर्घं वाक्यमस्ति, ह्रस्वं सरलं वाक्यं स्वीकरोमि। यदि भवान् आगच्छति चेत् अहं पुस्तकं ददामि, एतादृशं वाक्यं। किन्तु एवं वाक्यप्रयोगः न करणीयः। किमर्थम् इति चेत्, यदि इत्यस्य यः अर्थः सः एव अर्थः चेत् इत्यस्यापि, अतः तयोः अन्यतरः शब्दः प्रयोक्तव्यः, न तु द्वौ अपि। तन्नाम यदि शब्दः प्रयुक्तः चेत् चेत् शब्दः परिहरणीयः, चेत् प्रयुक्तं चेत् यदि शब्दः परिहरणीयः। समानार्थकयोः सहयोगः सह प्रयोगः न युज्यते। किञ्चित् स्पष्टीकरोमि। यदि इत्यस्य प्रयोगः यदि क्रियते, तेन सह तर्हि इत्यस्यापि शब्दस्य प्रयोगः क्रियते। सामान्यतः यदि पुस्तकम् अस्ति तर्हि अहं पठामि, यदि भवन्तः शृण्वन्ति तर्हि अहं पाठयामि। इत्युक्ते यदि शब्दः तर्हि इति शब्दमपि अपेक्षते। कदाचित् तर्हि इत्यस्य प्रयोगः न श्रूयेत, तत्रापि तस्य अध्याहारः करणीयः भवति। एवं यदि तर्हि इत्यनयोः शब्दयोः मिलित्वा यः अर्थः अस्ति, सः अर्थः एव चेत् इत्यस्यापि। अतः यदि तर्हि इत्यनयोः प्रयोगः क्रियतां, नो चेत् चेत् इति एकस्यैव शब्दस्य प्रयोगः क्रियताम् इति तात्पर्यम्। यदि शब्दः प्रयुक्तः चेत् चेत् शब्दः परिहरणीयः। यदि शब्दः प्रयुक्तः तर्हि चेत् शब्दः परिहरणीयः, चेत् प्रयुक्तं चेत् यदि शब्दः परिहरणीयः। समानार्थकयोः द्वयोः प्रयोगः न करणीयः। अग्रिमं वाक्यमस्ति, शैत्यात् तस्य नासिकातः सिंहाणः स्रवति। द्रवरूपं किञ्चित् नासिकातः स्रवति, तस्य सिंहाणः इति नाम अस्ति। शैत्यात् तस्य नासिकातः सिंहाणः स्रवति इति वाक्यम् अस्ति। अत्र
शैत्यातिथि न वक्तव्यम्। किं वक्तव्यं तर्हि? पीनसात् इति प्रयोक्तव्यम्। पीनसात् तस्य नासिकातः सिंहाणः स्रवति। किमर्थम् इति चेत् शैत्यं नाम किम्? शीतस्य भावः शैत्यम्। जलादिषु तत् दृश्यते। शैत्यं शीतलत्वं कुत्र दृश्यते? जलादिषु दृश्यते। हेमन्तादिषु कुज्झटिका हिमादि कारणतः परिसरे अपि शैत्यं दृश्यते। ज्वरादिषु प्रसंगेषु अपि शैत्यम् अनुभूयते। पीनसः तु नासिका संबद्धः कश्चन रोगः अस्ति। प्रतिश्यायः इति तस्य अपरं नाम। पीनसः इत्यर्थे अपरः शब्दः प्रतिश्यायः इति। नासिकातः स्रावः पीनसकारणतः जायते, न तु शैत्यकारणतः। पीनसः तु शैत्यकाले यथा तथैव औष्ण्यकाले अपि भवितुमर्हति। केषाञ्चित् महति घर्मकाले अपि पीनसः भवत्येव। अतः शैत्यम् अन्यत्, पीनसः अन्यः एव। तस्मात् कारणात् पीनसात् नासिका स्रवति अथवा नासिकातः सिंहाणः स्रवति। एवं वाक्यप्रयोगः करणीयः। पीनस शब्दः आगतः। अग्रे वदति ग्रन्थकारः, पीनस कारणतः निरन्तरं क्षुवः मम। एवं क्रियते, सः एव क्षुवः इति कथ्यते। पीनस कारणतः निरन्तरं क्षुवः मम भवति इति प्रयोगः क्रियते। किन्तु ग्रन्थकारः वदति क्षुवः इति अपशब्दः। किं वक्तव्यं तर्हि? क्षवः इति वा क्षुतम् इति वा प्रयोक्तव्यम्। क्षु इत्येव वक्तुम् इच्छति चेत् क्षुतम् इति कथ्यताम् अथवा क्षवः इति कथ्यताम्। किमर्थम् इति चेत् टु क्षु शब्दे इति धातुः भावे क्तप्रत्ययः चेत् क्षुतम् इति रूपं सिद्धं भवति। एवमेव टुक्षु शब्दे इति धातुः अप् प्रत्ययः भवति चेत् क्षवः इति रूपं सिद्धं भवति। उभयोः अपि अर्थः समानः। क्षुवः इत्यस्य साधुता नास्ति, अतः सः न प्रयोक्तव्यः। पीनसकारणतः निरन्तरं क्षवः भवति इति वा निरन्तरं क्षुतं भवति इति वा प्रयोगः करणीयः। अग्रिमं वाक्यम् अस्ति, सुभाषचन्द्रादीनां जन्मतः देशस्य घनता प्रवृद्धा। सुभाषचन्द्र बोसः अस्ति, भगत सिंहः अस्ति, चन्द्रशेखर आजादः अस्ति इत्यादीनां महापुरुषाणां जन्मकारणतः अस्माकं देशस्य घनता प्रवृद्धा इति वाक्यप्रयोगः भवति। किन्तु अत्र घनता इति प्रयोगः अस्थाने। घनता इति शब्दः अस्ति,
किन्तु उचिते स्थाने तस्य प्रयोगः कृतः नास्ति। घनता इति प्रयोगः अस्थाने। तर्हि किं वक्तव्यम् इति चेत् गौरवम् इति प्रयोक्तव्यम्। एतादृशानां महापुरुषाणां जन्मतः देशस्य गौरवं प्रवृद्धम् अस्ति इति वक्तव्यम्। किमर्थं घनता इति न वक्तव्यम् इति चेत् घनशब्दस्य सांद्रादयः अर्थाः सन्ति, किन्तु गौरवार्थकत्वं नास्ति तस्य। अतः पूर्वोक्ते वाक्ये घनता इति प्रयोगः अस्थाने, गौरवम् इति प्रयोगः एव औचित्यम् आवहति। ततः अग्रिमं वाक्यम् अस्ति। माता पुत्रमुद्दिश्य हितवचनं किञ्चित् वदति, किन्तु मातुः वचने पुत्रः लक्ष्यं न ददाति। माता हितवचनम् उक्तवती, किन्तु मातुः वचने पुत्रः लक्ष्यमेव न ददाति। एवं बहुत्र प्रयोगः क्रियमाणः श्रूयते। अत्रापि लक्ष्यम् इति पदम् अस्थाने। तर्हि किं वक्तव्यम्? मातुः वचने पुत्रः अवधानं न ददाति इति प्रयोक्तव्यम्। किमर्थम् इति चेत् लक्ष्यपदस्य उद्दिष्टं लक्षणेन युक्तम् इत्यादयः अर्थाः सन्ति। उद्दिष्टं तथैव लक्षणेन युक्तम् इत्यादयः अर्थाः सन्ति। उपर्युक्ते वाक्ये ते च अर्थाः न अभिप्रेताः। मातुः वचने पुत्रः लक्ष्यं न ददाति। अत्र उद्दिष्टम् इति वा लक्षणयुक्तम् इति वा अर्थः नाभिप्रेतः एव। अवधानम् इत्यर्थः अभिप्रेतः अस्ति। तर्हि अवधानं नाम किम् इति चेत् अवधानं नाम मनसः एकाग्रता। अतः लक्ष्यम् अन्यत् अवधानम् अन्यत् एव, तयोः न पर्यायता। अतः तात्पर्यम् एतादृशे प्रसंगे लक्ष्यशब्दस्य प्रयोगः न करणीयः, अवधानशब्दस्य प्रयोगः करणीयः। शुद्धिकौमुदी पुस्तके अग्रिमं पृष्ठं 4,100तमं पृष्ठम्। अग्रिमं वाक्यम् अस्ति। केचन जनाः ध्येयविहीनं जीवनं यापयन्ति। सर्वेषामपि जीवने किंचन ध्येयम् आवश्यकम्, किन्तु केचन जनाः ध्येयविहीनमेव जीवनं यापयन्ति इति वाक्यमस्ति। अत्र ध्येयपदस्य स्थाने लक्ष्यपदस्य निवेशनं वरम्। ध्येयविहीनं जीवनं यापयन्ति इति स्थाने लक्ष्यविहीनं जीवनं यापयन्ति इति कथनं वरम्। किमर्थम् इति चेत् ध्येयं नाम किम्? यत् ध्यातुं योग्यं, ध्यातुम् अर्हं वा तद् भवति ध्येयम्। ध्यातुं योग्यं,
ध्येयः सदा सवितृमण्डलमध्यवर्ती इति सूर्यं ध्यायामः। इत्युक्ते सूर्यः ध्यातुं योग्यः अस्ति, सः ध्येयः भवति। तदेव नपुंसकलिङ्गं किञ्चन अस्ति चेत् ध्येयम् इति भवति। अतः ध्येयम् इत्यस्य अर्थः ध्यातुं योग्यम् अथवा ध्यातुम् अर्हम्, तद्भवति ध्येयम्। ध्येयी चिन्तायाम् इति धातुः, तस्य यत् प्रत्ययः। लक्ष्यं तु उद्दिष्टं भवति। यद्यपि यत् लक्ष्यं भवति तद् ध्येयमेव भवति, तथापि ध्येयलक्ष्ययोः अस्ति एव सूक्ष्मः कश्चन भेदः। मया एतादृशं किञ्चित् करणीयम् इति कश्चन निर्णयं करोति, तद् तस्य लक्ष्यम् अस्ति। सर्वदापि सः तस्य एव ध्यानं करोति चेत् लक्ष्यमेव ध्येयमपि भवितुम् अर्हति। तथापि ग्रन्थकारः वदति कश्चन अलसः बालः अस्ति इति चिन्त्यताम्। परीक्षायाम् उत्तीर्णता प्राप्तिः तस्य लक्ष्यम्। उत्तीर्णता प्राप्तिः अस्ति, तद् तस्य लक्ष्यम्। किन्तु सः सर्वदा ध्यायति क्रीडादिकं। कस्य चिन्तां करोति सः इति चेत् सर्वदा क्रीडादिकस्य चिन्तां करोति। अतः सः सर्वदा ध्यायति क्रीडादिकम्। एतादृशे प्रसंगे तस्य लक्ष्यम् अन्यत्, ध्येयं भवति अन्यदेव। लक्ष्यमस्ति परीक्षायाम् उत्तीर्णता प्राप्तिः, ध्येयं किमस्ति इति चेत् क्रीडादिकमस्ति। एतद् भिन्नं भिन्नमेव अस्ति। तस्मात् तयोः अर्थभेदः स्फुटः। यद्यपि लक्ष्यं यस्य जीवने प्रमुखं, तस्य जीवने ध्येयमपि तदेव भवति इत्यतः ध्येयलक्ष्ययोः क्वचित् पर्यायता अपि संभवति। देशे सर्वत्र संस्कृतस्य प्रसारः अस्माकं लक्ष्यं। तथैव अस्माकं ध्यानविषयः अपि स एव। तस्य विषये वयं ध्यानं कुर्वन्तः भवामः, तदा तु अस्माकं लक्ष्यं, ध्येयं, ध्यानं सर्वं समानं भवितुमर्हति। ध्येयलक्ष्ययोः क्वचित् पर्यायता अपि संभवति। एतादृशेषु वाक्येषु स्मर्तव्यम् अत्र यत् एषा समानार्थकता क्वचिदेव संभवति। सर्वत्र समानतया अन्वेति इति न चिन्तनीयं, क्वचिदेव संभवति। किन्तु बहुत्र यस्य जीवनलक्ष्यं यदस्ति तस्यैव चिन्तां कुर्वन् सः भवति चेत् लक्ष्यमेव ध्येयमपि भवितुम् अर्हति। अग्रिमं वाक्यमस्ति कफदोषादिकारणतः शरीरेपि कृमिः जायते। प्रथमं कृमिः ऋकारसहितं कृमिः इति शब्दप्रयोगः, अनन्तरं कृमिः रकारसहितं कृमिः इति शब्दस्य प्रयोगः कृतः अस्ति। कृमिः कृमिः, कृमिः कृमिः इति रूपद्वयमपि साधु एव। पादविक्षेपार्थकस्य क्रमुधातोः क्रमुपादविक्षेपे क्राम्यति इत्यादि लट्लकार रूपाणि यस्य सः धातुः
तस्य धातोः इत् प्रत्ययः भवति चेत् क्रमि तमि शति स्तंभामत इच्च इति सूत्रेण किंचन सूत्रमस्ति, तेन सूत्रेण इत् प्रत्ययः भवति। तदा कृमिः इति रूपं सिद्धं भवति। क्रमु धातुः इत् प्रत्ययः कृमिः इति रूपं सिद्धम्। पूर्वसूत्रात् संप्रसारणस्य अनुवृत्तेः, तस्मात् पूर्वं यत् सूत्रम् उक्तमस्ति तस्मात् सूत्रात् संप्रसारणम् इत्यपि अनुवृत्तं भवति चेत् तदा तु कृमि इति यदस्ति कृमि इति भवति। संप्रसारणं सिद्धम् अभवत् इति कारणतः कृमिः इति रूपं सिद्ध्यति, कृमिः इत्यपि रूपम्। अतः रूपद्वयमपि साधु एव। कृमिकीटादयः इति उक्तं चेदपि साधु, कृमिकीटादयः इति उक्तं चेदपि साधु एव। तथा हि कोशः मेदिनी कोशे कृमिर्न कृमिवत् कीटे लाक्षायां कृमिलेखरे इति उक्तमस्ति मेदिनी कोशे। शब्दद्वयमपि तत्र उपात्तम् अस्ति। अग्रिमं वाक्यं परिशीलयामः। अद्य नाटके पात्रधारिणां वेषः उत्कृष्टः आसीत्। प्रथमः वेषः नाम मूर्धन्य षकार सहितः वेषः इति रूपम्। द्वितीयः वेषः तालव्य षकार सहितं रूपं वेषः इति। वेषः वेषः एतत् रूपद्वयमपि साधु एव। स्मरामः चेत् पूर्वमुक्तमासीत् अमरकोशः अमरकोशः मूर्धन्यषकार रूपोपेतमपि साधु, तालव्यषकारोपेतमपि साधु इति उक्तमासीत्। एवमेव वेषः वेषः इति रूपद्वयमपि साधु एव। वेषः इत्यत्र मूर्धन्य षकार सहिते रूपे विषिळ् व्याप्तौ इति धातुः, तस्य धातोः घञ् प्रत्ययः वेषः इति रूपम्। वेषः इति यः अस्ति तालव्य षकारोपेतः शब्दः, तत्र तो विषप्रवेशने इति धातुः, तस्य धातोः घञ् प्रत्ययः। तर्हि अर्थः कथं सिद्ध्यति इति चेत् विशन्ति नयनानि अत्र इति वेषः, सः अर्थः अपि सिद्ध्यति। तस्मात् कारणात् धातुभेदात् रूपभेदः। विषिळ् धातुः अस्ति चेत् वेषः इति रूपं, विषप्रवेशने इति धातुः अस्ति चेत् वेषः इति रूपम्। कथमपि भवतु रूपद्वयमपि साधु एव। अग्रिमं वाक्यम् अस्ति अहं सर्वविधेनापि भवतः साहाय्यं करिष्यामि। सर्वविधेनापि साहाय्यं करिष्यामि। दोषः। ग्रन्थकारः वदति सर्वविधया इति प्रयोगः करणीयः। सर्वविधेनापि न सर्वविधया। सर्वविधया इति प्रयोगः युक्ततरः।
दोषः इति न वदति, सर्वविधेन इति प्रयोगः दोषः इति न वदति ग्रन्थकारः। ततोपि सर्वविधया इति प्रयोगः युक्ततरः। किमर्थम् इति चेत् सः वदति विधा नाम प्रकारः, प्रकारार्थकः सः शब्दः स्त्रियां विधा इति। तथा हि कोशः विधा गजान्ने रुद्धै च प्रकारे वेतने विधौ इति मेदिनी कोशः। पुंसि नपुंसके वा सः शब्दः न आम्नातः। आम्नातः नाम पूर्वजैः प्रकटितः इत्यर्थः। सः शब्दः न आम्नातः। अतः विधेन इति रूपं न सिद्ध्यति। विधा शब्दस्य तृतीयान्त रूपम् एकवचनं विधया इति भवति, आकारान्त स्त्रीलिंग शब्दस्य। अतः विधया इति वक्तव्यं भवति। विध शब्दमेव स्वीकृत्य अग्रिमं वाक्यमपि वदति ग्रन्थकारः। पृष्ठसंख्या अस्ति 5,100 पृष्ठम्। सर्वविधैरपि उपायैः कार्यस्य सिद्धिः चिन्तनीया। सर्वविधैः अपि उपायैः कार्यसिद्धिः चिन्तनीया। सर्वविधैः इति प्रयोगः न दोषाय। तर्हि प्रश्नः भवति, विधा शब्दः आकारान्तः इति पूर्वम् उक्तम्, इदमिदानीम् उक्तम्। एवं स्थिते सर्वविधैः इति रूपं कथं? सर्वविधाभिः इति स्यात् खलु इति प्रश्नः उदीयात् कदाचित्। मास्तु तत्र भ्रान्तिः। सर्वविध शब्दः तु अकारान्तः। अतः सर्वविधैः इति तदीयं तृतीया बहुवचनान्तं रूपं साधु एव। सर्वविधैः इति प्रयोगः तदा युज्यते एव। विधा शब्दः आकारान्तः स्त्रीलिङ्गः इति तु सत्यमेव, किन्तु सर्वविध शब्दः तस्मात् अन्यः। विधा शब्दः अन्यः, सर्वविध शब्दः अन्यः एव। सः बहुव्रीहि समासान्तः। सर्वाः विधाः यस्य सः सर्वविधः, एवं बहुव्रीहि समासः भवितुम् अर्हति। अतः सर्वविध शब्दः बहुव्रीहि समासान्तः। अतः सः उपायस्य विशेषणं। सर्वविधः उपायः। उपाय शब्दः पुंसि, तस्मात् तद्विशेषणभूतः सर्वविध शब्दः अपि पुंसि एव। एवमेव अनेकविधाः, बहुविधाः, नानाविधाः इत्यादयः शब्दाः अपि भवन्ति विशेष्य निघ्नाः। विशेष्यस्य लिंगं वचनं च अनुसरन्ति। काव्यस्य विषये उच्यते, काव्यं तु त्रिविधं, गद्यं पद्यं चम्पूः इति काव्यं त्रिविधं। नाम तिस्रः विधाः यस्य तत् त्रिविधम्। अतः काव्यं त्रिविधम्।
नपुंसकेपि प्रयोगः भवितुमर्हति, तथैव पुल्लिङ्गेपि प्रयोगः भवत्येव। एवम् अस्माभिः ज्ञातव्यम्। अग्रिमं वाक्यमस्ति, साधु भवता समर्पकं कार्यं कृतम्। समर्पकं कार्यं कृतम्। इतोपि प्राचुर्येण प्रयुज्यमानम् अन्यत् वाक्यं वदामि। मया प्रश्नः कृतः, तेन समर्पकम् उत्तरं न दत्तम्। यत्किञ्चित् उत्तरम् उक्तमस्ति तेन मया तृप्तिः नानुभूता, तदाहं वदामि तेन समर्पकम् उत्तरं न दत्तम्। तत्सदृशं वाक्यमस्ति, भवता समर्पकं कार्यं कृतम्। समर्पकम् इति प्रयोगः अस्थाने। किं वक्तव्यं तर्हि? समुचितम् इति योग्यम् इति वा प्रयोक्तव्यम्। भवता समुचितं कार्यं कृतम्, भवता योग्यं कार्यं कृतम्, एवं प्रयोगः करणीयः। किमर्थम् इति चेत्, समर्पणं यः करोति सः भवति समर्पकः। कश्चन भक्तः अस्ति, सः मन्दिरम् आगच्छति, देवाय नैवेद्यं समर्पयति। अर्पणं कः कृतवान्? सः भक्तः कृतवान्। अतः सः भक्तः अस्ति समर्पकः, अर्पणकर्ता। अत्र तादृशः अर्थः न अभिप्रेतः। कार्यस्य समुचितत्वं सुयोग्यत्वं प्रतिपादनीयम् अस्ति अत्र। तस्मात् तादृशः एव पदप्रयोगः चिन्तनीयः। केचन संस्कृतशब्दाः यस्य अर्थस्य वाचकाः भवन्ति तस्यैव अर्थस्य वाचकाः न भवन्ति, ते यदा प्रादेशिकभाषायां प्रयुज्यन्ते। संस्कृतशब्दः एव प्रादेशिकभाषायामपि ते एव शब्दाः प्रयुज्यन्ते, किन्तु संस्कृते यम् अर्थं यच्छन्ति प्रादेशिकभाषायां तम् अर्थं न यच्छन्ति। अतः विषयेऽस्मिन् अवधानवद्भिः भवितव्यं प्रयोक्तृभिः। मातृभाषायां कस्मिंश्चित् विशिष्टे अर्थे तस्य प्रयोगः स्यात् नाम, संस्कृते तमेव अर्थं ददाति वा न वा सः शब्दः विचिन्त्य प्रयोगः करणीयः अस्ति। अवधानवद्भिः अस्माभिः भवितव्यम्। अग्रिमं वाक्यम् अस्ति, द्वयोर्मध्ये कलहः जातः, एकतरः क्रुद्धः अभवत्, क्रुद्धेन तेन गाली दत्ता, क्रुद्धेन तेन गाली दत्ता। गालिः इति प्रयोक्तव्यं, गालिः, किन्तु स च शब्दः अस्ति पुंसि, अतः गालिः दत्तः इति भवेत् आनुपूर्वी। गालिदानं किमेतत् प्रश्नः भवितुमर्हति। गालिर्नाम शपनं, निन्दनं वा निन्दा वा। गाल्यते, विक्रियते श्रवणमात्रेण मनः यस्मात् येन वा इति गालिः। यस्य श्रवणेन मनसि विकारः उत्पन्नः भवति, किमर्थं सः माम् एवं निन्दितवान् इति। अतः येन मनसः विक्रिया संपद्यते तादृशं भवति गाली। पुल्लिङ्गशब्दः सः भवति गालिः। गलप्रस्रवणे इति धातुः
से णिच् प्रत्ययः अनन्तरम् इत् प्रत्ययः गालिः शपनम् इति त्रिकाण्डकोशः। किमर्थं गालिदानप्रसङ्गः आयाति? तस्य शब्दस्य चिन्तनप्रसङ्गः किमर्थम् आगतः इति चेत् हिन्द्यादिभाषासु तस्य पदस्य महान् प्रयोगः अस्ति, किन्तु तस्य ईकारान्तता स्त्रीत्वञ्च दृश्यते। वो गाली देता है, गाली देना हिंदी भाषायां प्रसिद्धः प्रयोगः अस्ति। संस्कृत भाषायां तु तस्य इकारान्तता पुंस्त्वञ्च कोशकारैः निर्दिष्टं दृश्यते। अतः कश्चन कञ्चित् निन्दति चेत् सः गालिप्रदानं करोति, गालिं ददाति इति कथ्यतां, तत्र दोषः नास्ति, किन्तु सः शब्दः पुल्लिङ्गः इकारान्तः अस्ति, तेन गालिः दत्तः, सः गालिदानं करोति, वाक्यप्रयोगः भवितुमर्हति। षडधिकशततमं पृष्ठम् अग्रिमं वाक्यमस्ति। उद्याने जनाः आरामेण उपविशन्ति। यस्मिन् दिने अस्माकं कार्यालयस्य अवकाशः अस्ति, तस्मिन् दिने वयं सर्वेपि गृहे आरामेण उपविशामः। एतादृशानि वाक्यानि श्रूयन्ते। उद्याने जनाः आरामेण उपविशन्ति। आरामेण इति प्रयोगः अस्थाने। किं वक्तव्यं तर्हि? सुखेन उपविशन्ति अथवा ससुखम् उपविशन्ति इति वा प्रयोक्तव्यम्। वाक्यप्रयोक्ता सुखोपवेशनम् इच्छति। उद्याने किं कुर्वन्ति ते इति चेत् सुखेन उपवेशनं कुर्वन्ति। सुखोपवेशनं वक्तुम् इच्छति प्रयोक्ता, किन्तु पदप्रयोगः तेन अन्यथा कृतः अस्ति। आरामशब्दस्य उद्यानम् उपवनम् इति वा अर्थः। आरामशब्दस्य अर्थः एव उपवनम् इति। पुनः उद्याने आरामेण उपविशति, योग्यं न भवति। आरामः नाम उद्यानम् उपवनं न। सुखार्थकत्वं तस्य पदस्य नास्ति। आरामशब्दस्य सुखार्थकत्वं नास्ति। आरामः कदाचित् सुखं दद्यादपि। आरामः नाम उद्यानं। यदा अतीव क्लेशः भवति, मनसः परितापः भवति, कञ्चित् कालम् उद्यानं गत्वा आगच्छामः चेत् आनन्दः भवेत्। सः आरामः यः अस्ति, तस्य आरामस्य कदाचित् सुखार्थकत्वं स्यात्, किन्तु इदानीं यदुक्तमस्ति आरामेण उपविशति, तादृशं सुखदायकत्वं तस्य नास्ति। हिन्द्यादिभाषासु तदस्ति, न तु संस्कृते। स आरामेण उपविशति, तस्य बहु सामर्थ्यमस्ति। तत्सर्वमपि कार्यं सः आरामेण करोति, आराम से आरामेण करोति। तथा प्रयोगं वयं कुर्मः, किन्तु तथा न करणीयम्। प्रादेशिकभाषा प्रभावकारणतः क्रियमाणः प्रयोगः अयम्। तस्मात् एतस्य परिहारः करणीयः। उद्याने जनाः आरामेण उपविशन्ति इति न वक्तव्यम्। तस्मिन् वाक्येपि यदि आरामशब्दस्य प्रयोगं कर्तुम् इच्छन्ति
तर्हि उद्याने इति स्थाने आरामे इति उच्यताम्। आरामे जनाः सुखेन उपविशन्ति, उद्याने जनाः ससुखम् उपविशन्ति इति अर्थः सिद्धः भवति। अग्रिमं वाक्यमस्ति, कार्यक्रमान्ते कार्यकर्त्रा आभार प्रदर्शनं कृतम्। इदं वाक्यं समग्रे भारते केषुचित् राज्येषु अधिकतया श्रूयते। कार्यक्रमान्ते कार्यकर्त्रा आभार प्रदर्शनं कृतम् इति। कृतज्ञता ज्ञापिता, धन्यवादाः समर्पिताः इत्यादीनि वाक्यानि अत्र प्रयोक्तव्यानि। आभारः इति पदम् अस्थाने, आभार प्रदर्शनं करोति इति आभार शब्दस्य प्रयोगः अस्मिन् अर्थे न उचितः। भार शब्दस्य यः अर्थः सः एव अर्थः भवितुमर्हति आभार शब्दस्यापि। स च अर्थः अत्र न अभिप्रेतः। कार्यक्रमस्य अनन्तरम् आभार प्रदर्शनं करोति, भारः इति अर्थः अत्र न अभिप्रेतः एव। सभामागत्य जनैः शान्ततया उपविश्य यत् श्रुतं तदर्थं धन्यवादाः अर्पणीयाः, कृतज्ञता वा ज्ञापनीया। अतः तदनुगुणः एव वाक्यप्रयोगः चिन्तनीयः अत्र। प्रायः मातृभाषायाम् एवं प्रयोगः क्रियते इति कारणतः बहवः संस्कृतज्ञाः वयमपि एतस्य वाक्यस्य प्रयोगं कुर्वन्तः स्मः। कार्यक्रमस्य अन्ते सः आभार प्रदर्शनं करोति, अद्य भवान् आभार प्रदर्शनं करोतु इत्यादि शब्दस्य प्रयोगं वयं कुर्मः। किन्तु एतस्य परिहारः कृतः चेत् उत्तमम्। तत्सम्बद्धमेव अग्रिमं वाक्यमस्ति। भवता यत् उपकृतं तदर्थम् अहम् आभारी अस्मि, आभारी अस्मि। अत्रापि कृतज्ञः अस्मि इति प्रयोक्तव्यम्। आभारी अस्मि इति न, अहं कृतज्ञः अस्मि इति प्रयोक्तव्यम्। वाक्यान्तरं वा चिन्तनीयम्। पंडिताः सन्ति चेत् अहम् अधमर्णः अस्मि इति वदन्ति। तादृशं किमपि प्रयोगान्तरम् अस्माभिः चिन्तनीयम्। आभार शब्दस्य अर्थः पूर्वम् उक्तः एव, भार शब्दस्य एव अर्थः आभार शब्दस्यापि इति। वाक्यप्रयोक्ता कृतज्ञत्वम् इच्छति, आभार शब्दस्य तादृशं सामर्थ्यं नास्ति। तस्मात् स च परिहरणीयः एव एतादृशेषु प्रसंगेषु। इतोपि अनुवर्तते आभार शब्दः अग्रिमवाक्ये। किमपि लेखनं क्रियते, लेखः लिख्यते, तस्य लेखस्य उपोद्बलकरूपेण अन्यस्य कस्यचित् ग्रन्थस्य एकं भागं तत्र सः निर्दिशति, किमपि स्वीकरोति, तदा सः लिखति। लेखनस्य अन्ते लिख्यते साभारम् इति। कृतज्ञतापूर्वकं कस्माच्चित् मूलात् यदा विषयः उद्ध्रियते तदा प्रादेशिकभाषायां
एतादृशः प्रयोगः क्रियते। अन्यस्याः कस्याश्चित् पत्रिकायाः नाम लिखित्वा तस्याः पत्रिकायाः साभारं कृतज्ञतापूर्वकं स्वीकृतम् इत्यर्थे एवं लिख्यते। किन्तु न एषा संस्कृतशैली। आभार शब्दः न हि कृतज्ञतां गमयति। तर्हि किं लेखितुं शक्यम् इति चेत् अतः सकार्तज्ञम् उद्धृतम्, सकार्तज्ञम् उद्धृतम् इति वा कृतज्ञतापूर्वकम् उद्धृतम् इति वा इत्यादयः प्रयोगाः धन्यवादपूर्वकम् उद्धृतम् इति वा एवम् इत्यादयः प्रयोगाः अस्मिन् प्रसंगे चिन्तनीयाः भवन्ति। अतः आभार शब्द विषये त्रीणि वाक्यानि दर्शितानि सन्ति। तेषु सर्वेषु वाक्येषु आभार शब्दस्य परिहारः वरम् इति ग्रन्थकारः मन्यते। एतावदुक्त्वा अद्यतनं पाठं समापयामि। नमो नमः।